ॐ जद्दारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष्यं भवजलतरणीः सर्वतत्त्वानुतत्त्वम् योगिनां हंसतत्त्वं हरिहरनिमित्तं श्रीपतिर्वैष्णवानां शैवानां भैरवाख्यं पशुपतिरिति जासाक्ततत्त्वो च शक्तिः बौद्धानां बुद्धरूपं ऋषभजति वरं जैन सिद्धान्तसारं सादेवं पातु नित्यं कलिकुलगुहरं श्रीनीलशैलाधिनाथम्। पञ्चदशाध्यायः श्रीपुरुषोत्तमो योग। श्रीभगवानुवाच। ऊर्ध्वो मूलमध्यशाख मस्वस्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि जस्तं वेदः स वेदवित्। अधाश्वरधो प्रसुतां तस्य शाखां गुणः प्रवृद्धां विषयो प्रवालः। अधाश्च मूलाः ननु सन्ततानि कर्मानुबन्धीनि मनुष्यलोके। रूपमस्येह ततोपलभ्यते नन्तो न चार्दि।